म् पञ्चवक्त्रकम् गङ्गाधलम् दशभुजम् सर्वाफलनपुरोषिणम् नेलग्रेवं शशाङ्काकन्नागयज्ञोपवेदिनम् याघधर्मात्तरेजवयज्ञमभयप्रदम् शुद्धस्पतिकसङ्घाचन्द्रनेत्रम् पञ्चवक्त्रकम् गङ्गाधलम् दशभुजम् सर्वाफलनपुरोषिणम् नीलग्रेवम् शशाङ्काङ्कम् नागयज्ञोपके दिनम् व्याघ्रधर्मात्तरेजवयन्यभयत्रदम् <laughs> शुद्धस्पतिकसङ्घासम् गृहयत्रम् पञ्चवत्रगम् गङ्गाधरम् दशभुजम् सर्वाफलनपोषितम् नीलग्रेवम् शशाङ्काङ्क्रन्नागयज्ञोपके दिनम् या खधर्मात्तरे यञ्जवये गङ्गाधरम् दशभुजम् सर्वाफलनभूषितम् नेलग्रेवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् या खधर्मात्तरे शुद्धस्पतिकसङ्गाजम् धृणेत्रम् पञ्चवत्रकम् गङ्गाधलम् दशभुजम् सर्वाफलनभोषितम् नेलग्रेवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् याघधर्मात्तरेजवयन्यवभयप्रदम् शुद्धस्फटिकसङ्घाचम् त्रृणेत्रम् पञ्चवत्रकम् गङ्गाधरम् दशभुजम् सर्वाफलनपुरोम् नेलग्रेवं शशाङ्काङ्कम् नागयज्ञोपकेदिनम् याघर्मात्तरे यम् च भयज्ञमभयत्रदम् शुद्धस्फटिकसङ्गाकम् गृहेत्रम् पञ्चवत्पम् गङ्गाधरम् दशभुजम् सर्वाफलनपुरोम् ीलग्रीवं शशाङ्का क्वन्नागय ज्ञापके दिनम् याघधर्मात्तरे यञ्जभयज्ञभयप्रदम् शुद्धस्फटिकसङ्घाचन्द्रनेत्रम् पञ्चवत्प्रदम् गङ्गाधरम् दशभुजम् सर्वाभरपोषितम् नीलग्रेवम् शशाङ्का या खधर्मात्तरेजवयन्यवभयपदम् शुद्धस्फटिकसङ्घासम् गृहयत्रम् पञ्चवद्रकम् गङ्गाधरम् दशभुजम् सर्वाफलनपोषितम् नीलग्नेवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् या खधर्मात्तरे शुद्धस्पटिकसङ्गा